अस्तु। नमो नमः महोदय, अहं बहिः अस्मि, अतः वक्तुं न शक्नोमि महोदय। अस्तु अस्तु, चिन्ता मास्तु। अत्र पश्यन्तु, शिक्षिका कां पठति, शिक्षिका कथां पठति। प्रधानमंत्री महोदयः किं करोति? स्वच्छता स्वच्छताम्। प्रधानमंत्री महोदयः स्वच्छतां करोति। लतिका गीता श्रीमद्भगवद्गीता पठति। लतिका श्रीमद्भगवद्गीतां पठति। श्रीमद्भगवद्गीतां पठति। कथा कथां, संहिता संहितां, पत्रिका पत्रिकां, कविता कवितां, सूचना सूचनाम्। एवमेव भवन्तः वाक्यानि वदन्तु। लतिका गीतां पठति। सम्यक्, उत्तमम्। अन्यः? लतिका कथां पठति। हाँ, लतिका कथां पठति। पुनः ललिता संहितां पठति। संहितां पठति। अस्तु। कवितां पठति। किं पठति? लतिका पत्रिकां पठति। कवितां पठति। अस्तु, कवितां पठति। शोभनम्। लतिका सूचना, लतिका पत्रिकां पठति। हाँ, इतोपि नवीनं वाक्यं वदन्तु। इतोपि किं किं पठति? केवलं लतिका एतदेव पठति वा? एतावदेव? इतोपि किं पठति? किं करोति? अहं पुस्तकं अहं पुस्तकं पठामि। अस्तु, शोभनम्। अहं रामायणं पठामि। अहं मन्दिरं गच्छामि। अहं भोजनं करोमि। अस्तु, अहं पाकं करोमि। उत्तमम्। अहं अश्वः तृणं खादति। अश्वः तृणं खादति। शोभनम्। इदानीं पश्यन्तु भवत्यश्च मालिनी सम्मार्जनी। अत्र पश्यतु, सम्मार्जनी, मालिनी सम्मार्जनी, मालिनी सम्मार्जनीं नयति। सम्मार्जनीं, सम्मार्जनी न सम्मार्जनीं। आम् आम्, शोभनम्। इदानीं समीचीनं। मालिनी तथैव अङ्कनीं नयति। अङ्कनीं नयति। आम्, शोभनम्, उत्तमम्। इन्दिरा महोदय? मालिनी कर्तरीं नयति। ओम्। अंजु महोदय, भवती वदतु। मालिनी शोधनीं नयति। मालिनी शोधनीं नयति। जूली महोदय? मालिनी द्रोणीं नयति। आम्। राजश्री महोदय? मालिनी लेखनीं नयति। मालिनी लेखनीं नयतु। उत्तमम्। अलका महोदय? मालिनी घटीं नयति। मालिनी घटीं नयति। अस्तु, शोभनम्। सुशील महोदय? पल्लवी महोदय? मालिनी वेलनीं नयति। मालिनी वेल्लनीं मालिनी वेल्लनीं नयति। दीपक महोदय, भवान् कुत्र अस्ति? कां नयति वदतु। कूपी कूपीं, नाम ईकारान्त स्त्रीलिंग भविष्यति। कूपीं, कूपी कूपीं। मालिनी कूपीं नयति। अस्तु, अधिकम्। मालिनी दर्वीं नयति। दर्वीं नयति। शोभनम्, उत्तमम्। आनंद महोदय?
आनंद महोदय। मालिनी द्रोणीं नयति। मालिनी द्रोणीं नयति। मिहिका महोदय, मिहिका रावल महोदय। अस्तु गीता टोले मालिनी पुष्पं नयति। अस्तु शोभनं। गीता टोले महोदय। मालिनी पुष्पकं नयति। अंजू अनूप महोदय। अस्तु ये अवशिष्टाः पुनः अग्रे अवसरं दास्यामि भवद्भ्यः। तृतीया विभक्तिः प्रथमपुरुष एकवचनं यथा छुरिका छुरिकया, माता अथवा भगिनी छुरिकया फलं कर्तयति, सा द्विचक्रिकया गच्छति, जनाः नौकया गच्छन्ति। इदानीं वाक्यं पश्यामः। माता माला जपं करोति। माता माला मालया, छुरिका छुरिकया। एवमेव तत्र नाम परिवर्तनं। पेटिका पेटिकया, मापिका मापिकया, श्रद्धा श्रद्धया, गदा गदया। अब इदानीम् एकमेकं वाक्यं वदन्तु। सरस्वती महोदय। मालिनी तूलिकया लेखनं लिखति। लेखं लिखति लेखं लिखति अथवा लेखनं करोति। लेखनं वदति चेत् करोति, न लिखति चेत् लेखम्। अस्तु इंदिरा नारायणन महोदय। जननी लोकयानेन यात्रां करोति। सरस्वती महोदय उक्तवती खलु। अनूप महोदय, अंजू अनूप महोदय। शोभनम्। इदानीं वदिष्यति अलका महोदय। अहं छुरिकया शाकं कर्तयामि। अस्तु शोभनम्। इतोपि जूली महोदय। अत्र वाक्यानि दत्तानि सन्ति, तत्र तद्दृष्ट्वा वदन्तु। सेवकः पेटिकया भारवहनं करोति। आम् उत्तमं शोभनं। रुचिता जोशी महोदय। सीमा कोठारी महोदय। रमेशः मापिकया रेखाङ्कनं करोति। पल्लवी महोदये। श्रद्धया पूजां करोति। शोभनम्। राजश्री महोदय। पर्यटकाः नौकया गच्छन्ति। उत्तमम्, सम्यक्। अग्रे चलामः। दूरवाणी दूरवाण्या, सः दूरवाण्या सम्भाषणं करोति अथवा सम्भाषयति, सः दूरवाण्या सम्भाषयति। छात्रः लेखन्या लिखति, लेखन्या लेखं लिखति। सः अंकन्या चित्रम् अंकयति। इदानीं वाक्यानि पश्यामः चेत् रमा द्रोणी जलपूरणं करोति, रमा द्रोण्या जलपूरणं करोति। तथानुगुणम् इदानीं वाक्यं वदिष्यति अलका महोदये। वदतु। माता कर्तर्या वस्त्रकर्तनं करोति। आम् सुरेखा महोदय। बालिका लेखन्या लेखनं लिखति। सरस्वती महोदय।
रमा दोण्या जलपूरणं करोति आम शोभनम। इंदिरा महोदय, इंदिरा नारायणन महोदय। बालिका कूप्या जलम् आनयति। पल्लवी महोदय। भगिनी इल्या शाककर्तनं करोमि करोति। आनंद आनंद गोधाम गामकर महोदय। बालिका लेखन्या लेखनं लिखति। आम शोभनम। मिहिका रावल महोदय। बालकः अङ्कन्या चित्रलेखनं करोति। आम शोभनम। भवती कस्यां कक्षायां पठति अधुना? अहम् SYDA। BA। हाँ। अस्तु शोभनम, उत्तमं। गीता टोले महोदय। माता वस्त्रकर्तनं करोति। केन कथं वस्त्रकर्तनं करोति? कर्तरी कर्तर्या। कर्तर्या वस्त्रकर्तनं करोति। अस्तु शोभनम्। अग्रे चलामः। वायुयानम् अथवा विमानं विमानेन नपुंसकलिङ्गस्य कथं प्रयोगः भवति तत् वयं पश्यामः। जनाः विमानेन प्रयाणं कुर्वन्ति। उपनेत्रं सः उपनेत्रेण पश्यति। उपनेत्रम् उपनेत्रेण। कृषकः हलेन कर्षति। इदानीमस्ति वाक्यानि दत्तानि सन्ति। भवन्तः एतत् सर्वमपि योजयित्वा वाक्यानि एकमेकं वदन्तु। इंदिरा नारायणन महोदय। भक्तः पुष्पेण मालां निर्माति। कः पुष्पेण कः कः निर्माति। कः निर्माति? माला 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 मालां निर्माति, किन्तु कः निर्माति? कर्ता पुष्पेण। कर्ता कः अस्ति? पुष्पेण। बालिका बालिका अच्छा, बालिका। आम्, बालिका पुष्पेण मालां निर्माति। शोभनम्। जूली महोदय। बालकः पुस्तकेन पठति बालकः पुस्तकेन पठति। आम् शोभनम्। इदानीं वदिष्यति सुशील सिंह महोदय। बालकः फेनकेन स्नानं करोति। फेनकेन स्नानं करोति। शोभनम्। भवन्तः तज्ञाः सन्ति, केवलं वदन्ति एव न। राजश्री महोदय। नाम इत्युक्ते वदन्ति केचन, केचन तु स्वयमेव वदन्ति, केचन सन्ति तेषां नाम यथा प्रेरणां दत्तवान् आसीत् हनुमतः, तथैव भवद्भ्यः अपि आवश्यकता भवति न। भवन्तः स्वयमेव वदन्तु, हस्तमुत्थाप्य यथा अन्ये वदन्तु। सरस्वती महोदय भवती वदतु। बकः एकपादेन तिष्ठति आं शोभनं। राजश्री रामदास महोदय। राजश्री बकः एकपादेन तिष्ठति। अस्तु। अहं वदामि। सहोदरः विमानेन गच्छति। आं शोभनम्। आनन्द महोदय। पात्रेण जलं पिबामि। अस्तु। अंजु महोदय। वाक्यं। पल्लवी महोदय। पल्लवी। आम्। छात्रः पुस्तकेन अध्ययनं करोति। आं शोभनम्। दीपक त्यागी महोदय। अहं लोकयानेन गच्छामि। तावत्पर्यन्तं गच्छति भवान् वदति। अनन्तरं वदति कथं कः पाठयति। यत्किमपि पठितवन्तः तस्य अभ्यासः आवश्यकः। अभ्यासं न करिष्यन्ति चेत् न आगमिष्यति भाषा। अस्तु। राजश्री रामदास महोदय। राजश्री रामदास महोदय। आनन्देन वार्तालापं कुर्वन्तु। आम्। आनन्देन वार्तालापं कुर्वन्तु। गच्छति गतवान् नाम भूतकाले वतु प्रत्ययस्य वयं प्रयोगं पठितवन्तः। गच्छति गतवान्, आगच्छति आगतवान् न। खादति खादितवान्, पिबति पीतवान्, हसति हसितवान्, पश्यति दृष्टवान्। एवमेव अत्र सन्ति। अहम् एकं द्वयम् उदाहरणं वदामि, अनन्तरं तथानुगुणं भवन्तः वदन्तु। यथा
माता गच्छति क्षम्यतां पिता गच्छति पिता गतवान् पिता आपणं गतवान् न यदा नाम क्रिया अभवत् समाप्ता जाता तदा भवति अत्र अस्य प्रयोगः। तर्हि इन्दिरानारायणन् महोदय एकं वाक्यं वदतु। श्वः परीक्षा भविष्यति अतः अहम् अद्य एव पठितवती। पठितवती अस्तु। स्त्रीलिङ्गे पठितवती तदपि अस्तु बोधयामि। यथा गच्छति गतवती, आगच्छति आगतवती, लिखति लिखितवती, क्रीडति क्रीडितवती, वदति उक्तवती, करोति कृतवती, उत्तिष्ठति उत्थितवती, उपविशति उपविष्टवती। नाम यदि स्त्रीलिङ्गः भवति चेत् वति, पुल्लिङ्गः भवति चेत् वान्, तर्हि क्रीडितवान् पुल्लिङ्गे, सः क्रीडितवान्, सा क्रीडितवती। न ज्ञातवन्तः? अस्तु, इदानीं वदिष्यति सरस्वती महोदय। मातामही कथां वदति, मातामही कथां उक्तवती। उक्तवती, शोभनम्। मिहिका रावल महोदय। मिहिका रावल, सीमा को हाँ। बालिका भोजनं खादितवती। आम, शोभनम्। रुचिता महोदये। अधिगम कुशी महोदय। हाँ, पुस्तकं पठितवती। दीपक त्यागी महोदय। बालिका लिखति। हाँ, अलका महोदय। रामः सीतया सह वनं गतवान्। हाँ, सुशील महोदय। बालिका दुग्धं पीतवती। आम, शोभनम्। अभिदानीम् अग्रे ततः चलामः चेत् यदि पुल्लिङ्गस्य नाम तः प्रत्ययस्य प्रयोगः भवति तथैव, किन्तु नाम तत्र प्रायशः तु भवति कर्मवाच्यस्य प्रयोगः। एवमेव यत्र ता प्रत्ययस्य प्रयोगः भवति तर्हि तत्र गतः गता गतं लिङ्गानुसारं तत्र भवति परिवर्तनं। तर्हि यदि पुल्लिङ्गे अस्ति चेत् गतः, स्त्रीलिङ्गे गता, नपुंसकलिङ्गे गतं। ज्ञातवन्तः सर्वेपि? एवं किम् अस्मिन् विषये तु समस्या नास्ति मन्ये न? हाँ, तर्हि इदानीम् अत्र पश्यन्तु। गच्छति गतः गता गतं। यथा सः गच्छति तेन गतः तेन गतः, तथैव स्त्रीलिङ्गे अस्ति चेत् तया गतं, तया गृहं गतं। यदि केवलं नाम गृहम् इत्यादिकस्य वार्ता न चलति तु गता नाम कर्म अत्र प्रधान भवति। कर्मवाच्य अथवा कर्मवाच्ये भाववाच्ये च प्रयोगः भवति। तर्हि यथा छात्रेण लेखः लिखितः, छात्रेण लेखः लिखितः अथवा पाठः पठितः, छात्रेण पाठः पठितः, अध्यापकेन अध्यायः पाठितः। मूलरूपेण तु भविष्यति अध्यायं पाठितवान्। अध्यापिकया सूचीकृता, अध्यापिकया सूचीकृता, लेखिकया लेखः लिखितः। तत्र लेखः अस्ति अतः लिखितः। तत्र कर्ता इत्यस्य प्रधानता न भवति, कर्तुः प्रधानता न भवति। ज्ञातवन्तः सर्वेपि? एक बार और
अन्येषां का इच्छा अवगतवन्तः वा न? किमस्ति दीपक महोदय, भवान् प्रथम स्तरस्य एकवारम् इतोपि करोतु। न अहम् उक्तवान् एव आसम्, एकवारं प्रथम स्तरस्य इतोपि करिष्यति, तदा भाषायां प्रौढता आगमिष्यति। अन्यथा तु किञ्चित् मध्ये मध्ये काचित् समस्या भविष्यति एव न, यदा कदा। तर्हि एकवारं पुनः भवान् प्रथम स्तरस्य पठतु। अस्मिन् वारे अस्मिन् चक्रे एकवारं पुनः पञ्जीकरणं प्रथम स्तरस्य करोतु। स्वसमयानुगुणं पश्यतु, तत्र पठतु, अनन्तरं पुनः द्वितीयस्तरस्य पठतु। यतोहि निःशुल्कम् अस्ति, प्रतिमासं पठितुं शक्नोति, चिन्ता मास्तु। पुनः एकवारं किञ्चित् अहं वदामि यत् यत्र कर्मवाच्य भाववाच्ये वाक्यानि भवन्ति तत्र तः प्रत्ययस्य प्रयोगः भवति। प्रत्ययस्य तत्र यथा अत्र गतः गता गतं त्रिषु लिङ्गेषु भवति, तु लिङ्गानुसारं तत्र प्रयोगः क्रियते। इदानीम् एतत् भवन्तः पश्यन्तु, गच्छति इत्यस्य गतः गता गतम्, आगच्छति आगतः आगता आगतं, पठति पठितः पठिता पठितं न। इतोपि लिखति लिखितः लिखिता लिखितं, खादति खादितः खादिता खादितं, पिबति पीतः पीता पीतं, हसति हसितः हसिता हसितं, तेन हसितः तया हसितं, तया हसिता नाम यदि किन्तु यदि नपुंसकलिङ्गस्य किमपि वाक्यं तादृशं भविष्यत् चेत् हसितम्। अन्यथा यथा तेन पीतः, तेन जलं पीतं, यदि किमपि नास्ति चेत् पीतः करोति, यदि तथा तेन जलम् इति नपुंसकलिङ्गे, अतः तेन जलं पीतं, जलं पीतं, भोजनं खादितं, वस्त्रं धारितं। ज्ञातवन्तः? किञ्चित् नाम समस्या भविष्यति आरम्भे। यथा वदति, तेन कथा उक्ता, कथा उक्ता, तेन अथवा तया किमपि तत्र वक्तुं शक्नुमः। कथा इति अस्ति स्त्रीलिङ्गे, अतः उक्ता, कथा उक्ता। पठितः, लेखः पठितः। ज्ञातवन्तः कथं प्रयोगः भवति? तर्हि एकमेकं वाक्यं वदतु किञ्चित्। यत् इन्दिरा नारायणन् महोदय। बालकेन मन्दिरं गतम्। बालकेन मन्दिरं गतं, शोभनं। सरस्वती महोदय। युवकेन रोटिका खादिता। आम्, रोटिका खादिता। दापू चौधरी। बालिका बालिका बालकेन गृहं गतं। गता किं, कुत्र गता? ग्रामं गतं। बालिकया ग्रामः गतः। ग्रामः अस्ति खलु, ग्रामः, अतः गतः, ग्रामः गतः। राजश्री रामदास महोदय। बालिकया पद्यं पठितम्। आम्, अलका देवतर्षि महोदय। छात्रेण लेखः लिखितः। आम्, शोभनं। दीपक त्यागी महोदय।
सा उक्ता तेन उक्तम्। आम् अस्तु न तत्र आवश्यकता नास्ति यत् सा उक्ता एव भवेत् मूलरूपेण तत्र भवति कर्म वाच्ये यदि कर्म स्त्रीलिङ्गे अस्ति यथा कथा तर्हि उक्ता लेखः अस्ति तर्हि पठितः न एवमेव हा। अस्तु तर्हि अग्रे चलामः वयं कथायां वर्तमानकालिकक्रियाणां भूतकाले परिवर्तनम् इदानीम् अत्र भूतकाले परिवर्तनम् इत्यस्य कृते भवन्तः पठितवन्तः तत्र स्म इत्यस्य प्रयोगः वर्तमानकाले यदा भवति स्म तदा वर्तमानकालिकी या क्रिया अस्ति सा भूतकाले भवति तर्हि वर्तमानकाले वयं स्म इति योजयित्वा भूतकालस्य परिवर्तनं कर्तुं शक्नुमः तर्हि तत्र यथा भवन्तः पश्यन्ति अत्र एका कथा दृश्यते एकः काकः अस्ति तर्हि अस्ति इत्यस्य तु अस्ति स्म इति न भवति आसीत् एव कुर्वन्तु न आम् आसीत् एव अनन्तरं नाम योजयितुं शक्नुवन्ति स्म सः तृषितः भवति स्म अथवा नाम लङ्गलकारे प्रयोगं कर्तुं शक्नुवन्ति लङ्गलकारे इत्युक्ते अपठत् अगच्छत् अभवत् अखादत् अकरोत् अगच्छत् अपश्यत् अचिन्तयत् न अपिबत् तव तो भी कर सकते हैं किं तव तो का प्रयोग कर सकते हैं ना तब हाँ तदपि कर्तुं शक्नोति यतोहि तत्र गतवान् गतवती सः तृषितः भवति सः तृषितः अभवत् अथवा भूतवान् भूतवान् अस्तु तर्हि कः वदिष्यति हस्तमुत्थापयेत् एकमेकं यथा एकः काकः अस्ति एकः काकः आसीत् अलका महोदय अग्रे सः तृषितः अभवत् आम् या भूतवान् आम् शोभनं सरस्वती महोदय जलस्य अन्वेषणं करोति स्म। आम् शोभनम् उत्तमं गीता टोले महोदय सर्वत्र अपश्यत् आम् शोभनम् इंदिरा नारायणन महोदय सर्वत्र अपश्यत् इंदिरा नारायणन महोदय कुत्रापि जलम् एव न अदृश्यत् अपश्यत् अत्र अस्ति अस्ति चेत् आसीत् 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 दापू चौधरी महोदय सर्वत्र भ्रमति स्म सः सर्वत्र भ्रमति इत्यस्य किं भविष्यति भूतकाले सर्वत्र भ्रमति स्म भ्रमति स्म पुनः सुदूरं सुदूरं गच्छति स्म सुदूरं गच्छति स्म शोभनम् इदानीं वदिष्यति जूली भारती महोदय एकं घटम् अपश्यत् आम् आनंद महोदय जलं पातुं न अशक्नोत् जलं पातुं न अशक्नोत् तो नाशक्नोत् यथा नास्ति भवति खलु तथैव नाशक्नोत् दीपक त्यागी महोदय सः एकम् उपायम् अचिन्तयत्। आम् शोभनम् गीता टोले महोदय शिलाखण्डान् आनयति स्म शिलाखण्डान् आनयति स्म इंदिरा नारायणन महोदय
घटे स्थापयति स्म। मिहिका रावल महोदय। पुनः बहुशिलाखण्डान् आनयति स्म। स्नेहा शारंगधर महोदय। अस्तु अलका महोदय, भवती सर्वमपि वदतु, समाप्तं करोतु भवती। सर्वाणि अपि वाक्यानि वदतु भवती परिवर्त्य। पुनः बहुशिलाखण्डान् आनयति स्म, घटे स्थापयति स्म, जलम् उपरि आगच्छति स्म। काकस्य आनन्दः अभवत्। काकः सन्तोषेण जलम् अपिबत्, स्वनिडम् अगच्छत्, सुखेन जीवनम् अयापयत् अथवा यापयति स्म, यापितवान् न? यापितवान्। अस्तु, शोभनम्। अग्रे चलामः वयं। न एकं श्लोकं पठामः। श्लोकः अस्ति एकः, गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। अलका महोदय, एक बारं पठतु भवती। गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। विवेक शुक्ल महोदय। गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। विचक्षणाः न? एक अहं चिन्तयामि गीता जयन्ती आगच्छति, तर्हि तस्मिन् दिने तत्र भवतां सर्वेषां गीतायाः भवन्तः श्लोकान् श्रावयन्तु न? महोदय, न? तर्हि भवन्तः तस्य अभ्यासं तावत् कुर्वन्तु। लयः एवमेव भविष्यति, यतोहि अनुष्टुप् छन्दसि अस्ति। तर्हि तथैव गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। इदानीम् एतस्य वयम् अर्थं पठामः, जानीमः। कथं भवति, कः अर्थः? गते शोको न कर्तव्यः। गतः यत्किमपि समाप्तम्, अतीतं, व्यतीतं, तस्मिन् विषये शोकः न कर्तव्यः, तस्मिन् विषये न चिन्तनीयः, शोकः न करणीयः। गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्। भवितव्यं यत्किं भविष्यति, किं न इत्युक्ते भविष्यस्य चिन्तनं न चिन्तयेत्, न चिन्तयन्तु। भविष्यविषये न चिन्तयन्तु, न तु भूतकालस्य विषये शोकं कुर्वन्तु, न तथा च न तु भविष्यस्य विषये चिन्तयन्तु। तर्हि कुर्वन्तु किम् इति प्रश्नः आगच्छति न? तस्यैव उत्तरम् अन्ते अस्ति। वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। वर्तमानेन कालेन, वर्तमानेन कालेन, वर्तमानकालद्वारा, वर्तमानसमयेन इत्युक्ते न तु भूतकालस्य वार्ता करणीया, न भूतकालस्य विषये चिन्तनीयं, तथा न च भविष्यस्य विषये चिन्तनीयं। चिन्तनं करणीयमस्ति चेत् वर्तमानविषये, वर्तमानं यत् चलति तस्मिन् विषये न चिन्तयामः चेत् यत् अतीतं तत्तु नष्टमेव, किन्तु अस्माकं भविष्यमपि नष्टं भविष्यति न? अतः तस्मिन् विषये न अधिकं न चिन्तयन्तु। अतः वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। विचक्षणाः इत्युक्ते विद्वांसः, येषां
दृष्टिः समीचीना अस्ति तादृशाः अत्र यथा अस्ति बुद्धिमन्तः जनाः गतस्य शोकं दुःखं वा न कुर्वन्ति भविष्यस्य चिन्तनम् अपि न कुर्वन्ति सर्वदा वर्तमानसमयं तत्र किञ्चित् दोषः अस्ति अतः सम्यक् करोमि भविष्यस्य चिन्तनमपि न कुर्वन्ति सर्वदा वर्तमानसमयं दृष्ट्वा कार्यं कुर्वन्ति वर्तमान सम्यक् भविष्यति चेत् भविष्यं तु निश्चयेन निश्चप्रचं सम्यक् एव भविष्यति तर्हि तावत् यावत् एतावत् पठितवन्तः ततः अग्रे वयं चलामः तर्हि किञ्चित् यत् वयं पठितवन्तः स्मः न तस्य अग्रे ततः अग्रे अस्ति यथा पीडयति पीडनं करोति न्यञ्चति न्यञ्चनं करोति अनुसरति अनुसरणं करोति आलिङ्गति आलिङ्गनं करोति नाम प्रायशः अत्र ल्युट् प्रत्ययस्य प्रयोगः अस्ति ल्युट् प्रत्ययं योजयित्वा यत् वाक्यं निर्माणं कुर्मः इत्युक्ते तस्य विभागं कुर्मः तदा एवं वाक्यं भवति महोदय न्यञ्चति इत्युक्ते किं किं न्यञ्चति इत्युक्ते किं न्यञ्चति एक निमेष मयापि द्रष्टव्यः भविष्यति इदानीं किञ्चित् आसीत् इदानीं स्मरणे न आगच्छति एक निमेष चिन्तयन्नस्मि न्यञ्चति न्यञ्चति इत्युक्ते दूरे भवति धन्यवादः निमज्जनं करोति इत्युक्ते निमज्जनं तु नाम तद्भवति यथा धावनं भवति खलु अरे दन्तधावनं न किन्तु तस्य दन्तानां धावनं निमज्जनं नाम स्नानम् अब कीदृशं स्नानम् एतस्मिन् विषये आवश्यकं नास्ति शारीरिकस्नानम् अथवा मानसिकं स्नानं यत्किमपि भवतु तस्य नाम निमज्जति न निमज्जनं करोति ज्ञातवन्तः अस्तु खनति खननं करोति आयोजयति आयोजनं करोति तर्हि एकमेकं वाक्यं किं वयं वक्तुं शक्नुमः वा आं महोदय अस्तु तर्हि वदतु अर्चति अर्चनां करोति कः अर्चनां करोति अर्चकः अर्चना अर्चनां करोति अर्चकः अर्चनां करोति आं शोभनं पुनः साधुः जपति साधु किं जपति श्लोकं जपति साधुः श्लोकं जपति साधु मालां जपं करोति माला जप मालां जपति न जननी पुत्रं दालनं करोति जननी पुत्रस्य लालनं करोति पुत्रस्य यदि लालनं करोति इति वदति चेत् षष्ठी विभक्तेः पुत्रस्य लालनं करोति पुत्रस्य अथवा पुत्रं लालयति तत्र द्वितीया विभक्तेः प्रयोगः भविष्यति पुत्रस्य लालनं करोति अलका महोदय ग्वालः गौः दोहनं करोति ग्वालः गोः दोहनं करोति अथवा ग्वालः गवां दोग्धि न ग्वालः न गवां तु भविष्यति षष्ठी विभक्तिः न एक मिनिट् गवां तु षष्ठी विभक्तिः तत्र भविष्यति गवाम् इति न भविष्यति तत्र गवाम् इत्यस्य द्वितीया विभक्तिः नाम किं भविष्यति किं गावौ
द्वितीय विभक्ति गाम गाम न गामेव गाम गाम आं तदेव किञ्चित् सन्देहः आसीत् मम यत् गाम् इति भविष्यति वा न गाम यथा गाम् दोग्धि पयः तत्र सूत्रमेव अस्ति दुह्यात् पच दण्ड ची ब्रू सास् जी मत् मुषाम् अकथितं चैत्यनेन सूत्रेण षोडश धातूनां तत्र द्वितीया विभक्तौ प्रयोगः भवति तत्र उच्यते तत्र द्वितीया विभक्ति अतः समीचीनम् तर्हि एवमेव अग्रे चलामः वयम् एतेषां क्रियापदानां किं कृतवन्तः तर्हि विभागं कृतवन्तः न तद् यत्किमपि अहम् उक्तवान् आसं तदेव तस्य विवरणमस्ति इत्युक्ते क्रियायाः विभज्य प्रयोगं कृतवन्तः यथा छात्रः चाकलेहं लेढि माता पुत्रीं बिभर्ति तर्हि चाकलेहं पुत्रीं च किं कर्मपदं न चाकलेहं पुत्रीं यदा क्रियायाः विभज्य प्रयोगः भवति तदा कर्मपदस्य षष्ठी विभक्तिः भवति यथा अहम् उक्तवान् पुत्र्याः माता पुत्र्याः भरणं करोति छात्रः चाकलेहस्य लेहनं करोति एवं यत् अहम् उक्तवान् तदेव छात्रः चाकलेहं लेढि अथवा छात्रः चाकलेहस्य लेहनं करोति माता पुत्रीं बिभर्ति अथवा माता पुत्र्याः कर्मपदस्य षष्ठी विभक्तिः तथा च क्रियापदं यदस्ति तस्य परिवर्तनं कृत्वा तर्हि माता पुत्र्याः भरणं करोति एवमेव पुष्पं चिनोति भगिनी पुष्पं चिनोति किं भविष्यति जुली महोदय जुली महोदय चयनं करोति पुष्पस्य चयनं करोति अस्तु शोभनम् गीता टोले महोदय गीता महोदय सरस्वती महोदय वृक्षस्य आरोहणं करोति वृक्षस्य आरोहणं करोति उत्तमम् अधिगमकुशी महोदय इंदिरा नारायणन महोदय जननी घटस्य पूरणं करोति इतोपि वदतु भवती वाक्यम् एकम् अत्र अस्ति स्क्रीन् मध्ये तदपि वक्तुं शक्नोति अस्तु सुशील सिंह महोदय द्रष्टुं न शक्यते तत्र छात्रः विषयस्य मण्डनं करोति विषयस्य मण्डनं करोति अथवा विषयं मण्डयति द्वयमपि वदन्तु तदनन्तरं शोभनम् उत्तमं चलतु नाम भवन्तः अवगतवन्तः एतस्य अभ्यासं सम्यक् प्रकारेण भवन्तः कुर्वन्तु न किन्तु यत्र कुत्रापि कर्मपदं नापि भवति यत्र कर्मपदं भवति इत्युक्ते नाम कर्तृ पदं यदस्ति कर्तृवाच्यं न यत्र कर्तुः प्रधानता भवति तत्र तु कर्म भवति नाम कर्म भवति आवश्यकता न यत्र कर्म अस्ति इत्युक्ते कर्म सकर्मकक्रिया इति वक्तुं शक्यते यत्र सकर्मकक्रिया तत्र कर्म भवति किन्तु यत्र अकर्मक इत्युक्ते कर्म नास्ति अकर्मक अस्ति चेत् तत्र कर्तुः षष्ठी विभक्तिः भवति अत्र पश्यन्तु कर्तृपदं बालकः क्रियापदं वर्धते तर्हि बालकस्य वर्धनं भवति वर्धते इत्युक्ते वर्धनं भवति कस्य बालकस्य वर्धनं भवति बालिका नृत्यति
बालिकायाः नृत्यं भवति। बालिकायाः नृत्यं भवति। यत्र कर्मपदं न संभवति तत्र कर्तृपदस्य षष्ठी विभक्तिः भवति। अग्रे पश्यामः। यथा खगः डयते, तर्हि अत्र कर्मपदं नास्ति। कर्मपदं नास्ति, तर्हि अत्र खगस्य डयनं भवति। ज्ञातवन्तः? अनुजस्य शयनं भवति। तत्र नाम अत्र पश्यन्तु, तत्र करोति इत्यादिकं किमपि अन्यं भवितुं शक्नोति स्म, किन्तु अत्र षष्ठी विभक्तेः अनन्तरम् इत्युक्ते वर्धते वर्धनं भवति। तत्र कथमासीत्? यथा जिम्भनं तत्र करोति इति आसीत्, यतोहि कर्तुः प्रधानता आसीत्, कर्तृप्रथमम् आसीत्। अत्र भाववाच्यमस्ति, कर्मक्रिया अस्ति, अतः अत्र भवति इति भवति। सेते शयनं भवति, तर्हि अनुजः, अनुजस्य शयनं भवति। दीपः ज्वलति, दीपस्य ज्वलनं भवति। एवं प्रकारेण तत्र वयं परिवर्तनं कर्तुं शक्नुमः। बालः रोदिति, बालस्य रोदनं भवति। ज्ञातवन्तः सर्वेपि? शुनकः भाषति, शुनकस्य भाषणं भवति। तर्हि वदन्तु भवन्तः एकमेकं वाक्यं। चोरस्य धावनं भवति। चोरस्य धावनं भवति। अस्तु, अन्यः? पुष्पस्य विकसनं भवति। पुष्पस्य विकसनं भवति। अस्तु, शोभनम्। यात्रिकस्य भ्रमणं भवति। यात्रिकस्य भ्रमणं भवति। आम्, शोभनम्। सिंहस्य गर्जनं करोति। सिंहस्य गर्जनं भवति। आम्, चोरस्य धावनं भवति। उत्तमं, सर्वेपि ज्ञातवन्तः। आम्, वृद्धस्य उपविशं भवति। किम्? वृद्धस्य उपविशं भवति। वृद्धस्य उपविशं भवति। उपविशमिति न अहं ज्ञातवान्, किं वक्तुम्? अस्तु, चलतु, भवतु, चिन्ता मास्तु। अग्रे चलामः। एतेन प्रकारेण वयं क्रियापदं विभज्य प्रयोगं कर्तुं शक्नुमः। मन्ये सर्वेपि ज्ञातवन्तः स्युः। अजन्तनपुंसकलिङ्गशब्दानां द्वितीया तृतीया विभक्तयोः वाक्यप्रयोगः कथं भवति अथ अत्र पश्यन्तु। बालकः किं करोति? बालकः खादति। बालकः किं खादति? बालकः फलं खादति अथवा सेवफलं खादति। अत्र बालिका पश्यति। तर्हि किं पश्यति? बालिका मन्दिरं पश्यति। मन्दिरं पश्यति, पुष्पं पश्यति अथवा पुष्पं चिनोति, व्यजनं चालयति अथवा व्यजनं चलति, वातायनम् अस्ति। अत्र अस्ति यदि, किन्तु बालिका दूरदर्शनं पश्यति, दूरदर्शनं चालयति। नाम अत्र द्वितीया विभक्तिः भविष्यति यत् वयं पठितवन्तः यथा उपरि, न तथैव नपुंसकलिङ्गे द्वितीया विभक्तेः प्रयोगः यथा प्रथमा विभक्तौ भवति तथैव द्वितीया विभक्तौ अपि भवति। अतः मन्ये समस्या न स्यात्। तर्हि एकमेकं शीघ्रं शीघ्रं वाक्यं वदन्तु, अथवा एकवारं यथा हलं हले हलानि। एकः वदिष्यति, कश्चित् विवेक शुक्ल महोदय। आम्, वदतु। पुस्तकं पुस्तके पुस्तकानि। हाँ, अग्रे वस्त्राणि। इंदिरा महोदय। चित्राणि। विवेक शुक्ल महोदय।
सरस्वती महोदय, नाटकानि पल्लवी महोदय, पल्लवी महोदय, उत्तराणि स्नेहा महोदय, एकम एकम एव वाक्यं वदन्। अधिगम कुशी महोदय, अस्तु। जूली भारती महोदय, यंत्रम यंत्रे यंत्राणि। अलका महोदय, वस्त्रम वस्त्रे वस्त्राणि। दीपक त्यागी महोदय, दापू चौधरी महोदय, वस्त्रं वस्त्रे वस्त्राणि। इतोपि स्नेहा सारंगधर महोदय, व्यजनं व्यजने व्यजनानि पल्लवी महोदय, वाक्यं वाक्ये वाक्यानि इंदिरा महोदय, कलत्रं कलत्रे कलत्राणि। मिहिका रावल महोदय, पर्णं पर्णे पर्णानि। गीता महोदय, नेत्रं नेत्रे नेत्राणि अत्र एकवारं भवन्तः पश्यन्तु अपि विमानं तृतीयविभक्तेः प्रयोगः कथं भवति। विमानेन जनाः विमानेन प्रयाणं कुर्वन्ति, यथा पुल्लिङ्गस्य तथैव नपुंसकलिङ्गस्य अपि भवति। उपनेत्रम् उपनेत्रेण, सः उपनेत्रेण पश्यति। फलेन, एतत्तु जातमेव न, पूर्वं तु अहं बोधितवान् एव आसं खलु न। एतत् जातमस्ति अग्रे। फलेन फलाभ्यां फलैः, एतदपि जातं न अभवत्। अत्र पश्यन्तु, हलैः हलेन इत्युक्ते एकहलेन हलाभ्यां, तत्र द्वौ हलौ नाम द्वे हले भवतः, अनन्तरं हलानि भवन्ति, हलं हले हलानि, अतः हलैः कृषिक्षेत्रस्य कर्षणं करोति। अग्रे चलामः। अजन्तपुल्लिङ्गशब्दाः चतुर्थी पञ्चमी विभक्तिश्च। इदानीम् अकारान्तपुल्लिङ्गशब्दाः एकवचनं द्विवचनं बहुवचनं। इदानीं चतुर्थी विभक्तौ वयं पश्यामः। अत्र रामः रामाय, चषकः चषकाय, बालकः बालकाय, वृक्षः वृक्षाय, छात्रः छात्राय, हस्तः हस्ताय। तर्हि एकवारम् अहं नाम पूर्णं दर्शयामि। वयं पूर्णं वदामः। रामः रामाय रामाभ्यां रामेभ्यः, चषकाय चषकाभ्यां चषकेभ्यः, बालकाय बालकाभ्यां बालकेभ्यः, छात्राय छात्राभ्यां छात्रेभ्यः, वृक्षाय वृक्षाभ्यां वृक्षेभ्यः, हस्ताय हस्ताभ्यां हस्तेभ्यः। एवं प्रकारेण तत्र अत्र वाक्यानि भवन्ति। तर्हि एतेषां वयम् अभ्यासं कुर्मः। यदि कापि समस्या अग्रे भवति चेत् मां सूचयन्तु। इतोपि तु कस्यापि अन्या कापि वार्ता नास्ति। इतोपि यदस्ति, इतः अग्रे अकारान्तात् परं वयं श्वः पठिष्यामः। किञ्चिदेव अवशिष्टमस्ति। पुनः नाम वयं अष्टमदिवसस्य PDF तु अहं समूहे प्रेषितवान् एव। नवमदिवसस्य श्वः प्रेषयिष्यामि। तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। यदि कस्यचित् कोऽपि प्रश्नः अस्ति चेत् अनन्तरं प्रष्टुं शक्नोति। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। इदानीं वदन्तु भवन्तः यत् किं नाम इतोपि का कुत्र समस्या अस्ति? कुत्रचित् समस्या अस्ति वा पठने अथवा मम पाठने? यदि दोषः अस्ति कुत्रचिदपि न, तो भवन्तः बोधयितुं शक्नुवन्ति। यतोहि
न हि सर्वः सर्वं जानाति सर्वज्ञो नास्ति कश्चन। आवश्यकं नास्ति यत् सर्वः सर्वे सर्वमपि जानीयुः, न तु सर्वज्ञः अस्ति कश्चन, कश्चन सर्वज्ञः नास्ति यः सर्वमपि जानीयात्। इत्युक्ते केवलम् एकः ईश्वरः एव अस्ति यः सर्वमपि जानाति। तस्यातिरिक्तं तमतिरिच्य न कोऽपि अन्यः। इतोपि कस्यापि नास्ति कापि जिज्ञासा? नास्ति। अस्तु, तर्हि भवन्तः महोदय चतुर्थ पंच और षड का PDF भेज देते। अच्छा, ठीक अस्तु, अहं प्रेषयिष्यामि। यदि तत्र नास्ति चेत् अहं प्रेषयिष्यामि। भवान् सम्यक् पाठयति।